अष्टादशोऽध्यायः हरिवंशसंहितायाम् अद्य किम् अध्येते? हरिवंशसंहितायाम् अष्टादशोऽध्यायः सुदर्शन सप्ताक्षरी अच्छा, नवाक्षरी इत्यादि। दशाक्षरमन्त्रोद्धारः। तद् एकोनविंशति नवाक्षरपर्यन्तम् ऊनविंश ये जातम् हाँ। अष्टादश। अच्छा, ऊनविंशत्याः त्रिधा षष्ठबीजकथनम्। दशाक्षरी महाविद्या शक्तिः सौदर्शिनी त्वयम् स्थूल सूक्ष्म पराकारा विष्णु संकल्प रूपिणी ओम नारायणः परो व्यक्ता दण्डम् अव्यक्त संभवः अण्डस्यान्तस्तु मे लोकाः सप्त दीपाच मेदिनी सर्वभावानुगा विष्णु परा सौदर्शिनी स्थितिः आकाशादि यतु जातः तद्दिनम् आकाशम् आरभ्य पृथिवी पर्यन्तं भूतिभेदानुयायिनी सौ सूक्ष्म त्रिविधम यद स्थूल सूक्ष्म पराकारा विष्णु संकल्प रूपिणी या सौदर्शिनी शक्ति ही प्रोक्तम सा सौदर्शिनी शक्ति ही स्थूला भवति पंचभूतात्मिका नहीं परा भवति सर्वभावानुगा सर्वव्यापिनी सूक्ष्मा भवति पृथिव्यादि तत्वेषु व्याप्ता परा भवति सर्वभावानुगा सूक्ष्मा भवति आकाशादि तत्वेषु अनुयायिनी अर्थात व्यापिनी और परा भवति तत्तद दुरित दैत्योघ तमो विध्वंसनात्मिका परा प्रोक्तम परा नाम परा भवति विचित्र संकल्प सदसद्भाव भाविनी परा आकाशादिषु व्याप्ता सूक्ष्म और दुरित दैत्यानां समूह रूपी तमसः विध्वंसनात्मिका स्थूल चक्र स्वरूपा एवं त्रिविधा भक्ति त्रेधा पंचम बीज कथनम परमात्मानमादाय योजयेद् उदयेन तु परमात्मा किं भवति? परमात्मा अकारः। हाँ, परमात्मा अकारः। योजयेद् उदयेन तु प्रधानं संस्परिभूय परम बीजं तु पंचमम् सूर्यमुद्दाम कालाढ्यं सूक्ष्मं तद्बीजमुच्यते सप्राणं भुवनाधारं रक्षो दुरितमर्दनं स्थूलं तु पंचमं बीजं सौदर्शनम् अनुत्तमम्। ये अस्य हिन्द्यां किं लिखितं? सौदर्शन। अच्छा, ये जातं तद्दिनं अधीतं आसीत् अस्माभिः। बहु नवाक्षरी प्रणवेन समाक्रांता सप्ताक्षरी भवति और स्वशक्त्या हृल्लेखया समाक्रांता भवति अष्टाक्षरी श्रीबीजेन समाक्रांता भवति नवाक्षरी। अंगसिद्ध्यर्थम अंगमन्त्राः हृदय शिरः शिखा कवच नेत्र इत्यादीनामपि तद्दिनं जातम्। इदं नानाविधैर्बीजैः हृदयादि अंग संततौ हृदय शिरः शिखा कवच नेत्र अस्त्र इत्यादीनां संततौ योजयेत् चक्रमन्त्रं तु तथा तन्मे निशामय। चक्रमन्त्रं यत् हृदयादि स्थानेषु न्यस्तव्यं तत्र किं भवति तत् किमस्ति इति अग्रे 19तमे अध्याये निरूप्यते। एतद् दिव्यं भर्गो देवस्य धीमहि इति अस्माभिः पुनः द्विवारं माम्रेडनं द्विवारम् अस्य आवृत्तिः भवति। यत्तद् ज्ञानमयं दिव्यं गुणानां प्रकृतिपरा पञ्चानां तु बलादीनां नित्यशुद्धं निरञ्जनं तन्नाम हृदयं मन्त्रं स षाड्गुण्यमयो यतः। हृदय मंत्रम हृदयाय नमः इति तत् प्रणवः भविष्यति। प्रथमस्य हिन्द्याम् अनुवादः किमस्ति? जो दिव्य हृदय मंत्र नित्य शुद्ध निरंजन है, ज्ञानमय है तथा पांचों बल आदि गुणों की परा प्रकृति की परा
अच्छा, ये परा प्रकृति है, उसका नाम ही हृदय मंत्र है, क्योंकि वो षाड्गुण्यमय है। तस्य वाचकम आकारम उद्धरेत मनसा सुधि ज्ञानत्वाद अप्रमेयञ्च अप्रमेयः भवति अकारः आकार प्रथमो व्यापक स्मृतः व्यापकः आकारः आनंद आदिदेवश्च गोपनश्चेति आम गोपनी गोपनश्चेति षड्विधः तस्मात् क्रमात् संगृह्य तद्ज्ञानं सांकर्षणमनुत्तमं तत्तत् विशेष संयोगात् विशेष्य तन्मयः सदा इत्याभाव समायोगात् ज्ञानात्मा मंत्रराट स्वयं हृदयाय नमः इति पश्चात् किं व्यक्त्यर्थं संप्रयुज्यते। ओम हृदयाय नमः। हृदयाय नमः यजूं श्री स्वाहा सह शिखायै वषट् और पुनः अनेनैव पुनः क्रियते। सहस्रारं चक्रात्मने नमः। यद्वा सहस्रार इत्यनेनपि सहस्रार सहस्रार हुम फट् हुम फट् वीति बीजेन निर्दिष्टा तत्रैश्वर्यं महद्धरेः ऐश्वर्यं च शिरस्थाने तत्तत् यत्तत् सर्वोपरि स्थितम् अविघातात्मकं यत्तत् इच्छायारूपम् उत्तमं समिद्धं रमणीयं तद् अमृतस्य आश्रयः परः अमृतस्य आश्रयः सकारः सः वीति तद् द्योतकं बीजं येन संयोजयेत् शिरः तेन वीति तत्र वीति दिवि तद्योतकं बीजं येन संयोजयेत् शिरः तेन संयोजितश्चक्र मंत्रः ऐश्वर्यब्रह्मितः इच्छामिन्धान एवास्य मंत्रिणः संप्रकाशने ततस्तत् शिरसि स्वाहा व्यक्त्यर्थं संप्रयोजयेत्। एतावता शिरो मंत्रः हृदय मंत्रः शिरा मंत्र शिखा मंत्रः ओम हृदयाय नमः जूम सह शिखायै वषट् अमृता सोमरूपा च यासा तृप्तिमयी परा सकारः जगत प्रकृतिरीशाना विष्णुशक्ति परावरा तस्यायो भुवनाकार उद्दामोदयो मलः सु इत्येवं समाख्याता शक्तिस्तेन उक्ता सती। ओम हृदयाय नमः हृदयाय नमः ओम हृदयाय नमः जूम शिरा मंत्रः सह शिखा मंत्रः अमृता सोमरूपा च इत्यादि तया स भेदितः शक्त्या शक्त्यात्मा संप्रकाशते यासा कुंडलिनी शक्ति हृदयस्था समीरिता योगिभिर्या शिखा तस्य दिव्या दीपाकृति परा प्रसरत्यूर्ध्वभागे तु शिखा स्थाने विराजते अतः शक्ति शिखा स्थाने न्यासस्य तस्यास्ततः स्मृतः शिखायै वषट् इत्येवं व्यक्त्यर्थं संप्रयुज्यते। न्यासः इदानीं कवचाय कवच मंत्र ऊर्जो नाम समुद्दिष्टो बलं विष्णु समूर्जितं प्रज्ञाधारण सामर्थ्यं नित्यतृप्ति परम सर्वकार्ये नियुक्त श्रमाभावे हि तृप्यति अशेष भुवनाधारस्तद्बलं परिगीयते। अच्छा ज्ञानापानादिका सा च प्रोक्ता गति चतुर्गतिमयी प्राणो बलं च परिगीयते अजितो भगवान् येन जयत्यखिलमच्युत एतैर्गुणैः समायुक्तं बलं वैष्णव तद्वैष्णवं महत् अप्रमेयमनाद्यं तत् सूर्यशब्देन गीयते बलेन भेदितो मंत्रो बलात्मा व्यवतिष्ठते बलं चाखिलगात्रेषु मूर्छितं विपुलं महत् अंशयोस्तदभिव्यक्तिस्तत्रैव विन्यसेत कवचाय हुं व्यक्त्यर्थं संप्रयोजयेत्। तत्र किं वर्तते एकविंशतितमः पुनः पठ्यते। एकविंशतितमः ये हिंदी ना हिंदी इन गुणों से युक्त होने कारण वो महान वैष्णव बल अप्रमेय है अनादि है और उसे सूर्य शब्द से कहा गया है। बल से भेदन किया गया मंत्र भी बलात्मा रूप में स्थित रहता है। यह महान विपुल बल सारे शरीर में फैला हुआ है किंतु उसकी अभिव्यक्ति दोनों कंधों में होती है, इसलिए उसकी अभिव्यक्ति के लिए दोनों कंधों में ही
सूर्य कवचाय हुम मंत्र से न्यास करना चाहिए। ऐसा है। अच्छा, सूर्य कवचाय हूँ। हाँ, सूर्य कवचाय हुम महासुदर्शनाय अस्त्राय फट् अत्र इन्द्रियां लिखितम्। हिन्द्यां वर्तते। महत्ता न्यूनता भाव सस्याद विकारिता पठ्यताम्। महत्ता न्यूनता भावः सजस्यादविकारिता अव्याहतः स्वसङ्कल्पः सुशब्दार्थो निरूपितः चेतना चेतनं विश्वं स्वकल्पेन भावयन् यस्यादविकृतः सोऽस्य भावो महासुदर्शनः। सुदर्शन इति पदे सु इत्यनेन किम् अभिप्रेतम्? सु अव्याहत स्वसङ्कल्पः। अव्याहतः स्वसङ्कल्पः। अस्य पुरा एकवारं सुदर्शनम् इति अस्य व्युत्पत्तिः प्रथमेऽध्यायेऽपि वर्तते। तत्र दर्शनं नाम ईक्षा विमर्शः इति अस्य अर्थः कृतम्। चेतना चेतनं विश्वं स्वसङ्कल्पेन भावयन् यः स्याद् अविकृतः स्वस्य भावो महासुदर्शनः। महासुदर्शनस्य भावः महासुदर्शनः। तद्वीर्यं तच्च शास्त्रोक्तं यद् दुष्टदमनात्मकं शान्तिदं सर्वपापानां शङ्करं जगतामपि। पापानां शांतिप्रदम और जगतां शंकरम। शम अर्थात मंगलम करो, मंगलम करोति। शम नाम सर्वानर्थ निवृत्ति परमानंद रूपः शम तत्करोति शंकरः शंकरम। विकार विरहो दैत्यमर्दिनः परमात्मनः महासुदर्शन इत्येवं तद्वीर्यं बहुधा उच्यते। सूर्य सुदर्शन तद्वीर्यं बहुधा उच्यते। वीरेण भेदितो मंत्रो वीर्यात्मा व्यवतिष्ठते तस्य हस्ततले स्थाने ततस्तत् तत्र विन्यसेत्। हस्ते यतो हि अस्त्र बलम् इति बलरूप सूर्य इत्यस्य कवचयो स्कन्धयो स्थानं भवति। अतएव कवचाय हुम् इति अस्त्रमन्त्रस्य हस्ते भवति। अतएव अस्त्राय फट्। ततो अस्त्राय फट् इत्येवं व्यक्त्यर्थं संप्रयोजयेत्। सुदर्शनस्त्राय फट् अंतर्बोध नेत्र मंत्रः अंतर्बोध स्वरूपो यः प्राकृत ध्वान्तनाशनः। प्राकृत ध्वांस प्राकृतं यत् भवति प्राकृत ध्वान्तः भवति ये यत् शास्त्र सज्जन संपर्क रहितानां जनानां यत् जल्पितं भवति तत् प्राकृतं। तेन यत् कुहकं जन्यते तस्य नाशकः। अंतर्बोध स्वरूपो यः प्राकृत ध्वान्तनाशनः सूर्यवत् तपतः तस्य ज्वाला अपि ऊर्ध्वगामिनी। पुरुषाणाम् अशेषाणाम् ऐश्वर्यात् निरपेक्षता अमृताधार रूपत्वम् अनिशं जन्मघातकम्। नैरपेक्षेण यत्तस्य तत्तेजः समुदाहृतं ज्वाला शब्देन तत्तेजो वैष्णवं बहुधैर्यते। तेजसा भेदितो मंत्रः तेजो रूपे तेजोरूपोऽवतिष्ठते। तेजसो नयनं स्थानं। तेजः तत्र दृक्शक्ति इत्यस्य तेजः ज्योतिः रूपः नेत्रयोर्भवति। तेजसो नयनं स्थानं अतस्तत् तत्र विन्यसेत्। वौषण्नेत्रत्रयायेति व्यत्यासाद् व्यक्तये तेजः नेत्रत्रयाय भवति। जी हिन्द्यां वर्तते तेजः नेत्रत्रयाय भवति। नेत्रत्रयाय नहीं किं तेजसे किं तेजः नेत्रत्रयाय भवति। तेजः इति अत्र ङेन्तं भविष्यति। तेजसे नेत्रत्रयाय भविष्यति। तेजः तेजः नेत्र ये हृदयादि षडंगानां देवतानां मंत्राणाम् एतावता उल्लेखः कृतम्। अग्रे उपांगमन्त्रः कुक्षिपृष्ठांस युगमोरु जानुपादयुगेषु च शाद्यर्णान् व्यापि संयुक्तान् ज्ञानाद्यैर्मनसा सह विन्यसेत् षड्गुणात्म इव मन्त्रिदेह प्रजायते। उपांगमन्त्राणां किं प्रयोजनं किमस्ति? कुक्षी स्थाने पृष्ठे जानु उरु युगले जानुः पादयुगले शका शाद्यर्णा श श स ह क्ष इत्यादीनां व्यापि संयुक्तां व्यापि ही क्षकारः मन्ये। हकारः वा हकारः व्यापि
ज्ञानाभ्यैरमनसा सह विन्यसेद षड्गुणात्मैव मन्त्रिदेह प्रजायते। तेषां कुक्ष्यादिस्थानेषु न्यासेन मन्त्रिदेह प्रजायते। शरीरं मन्त्रात्मकं भवति। अप्रमेयो गतध्वंसी पंथा स्वर्गापवर्गयोः रामयोगियो भावो विष्णुसङ्कल्पजृम्भितः अशेष दुरितप्लोषात् सोऽग्निरित्युच्यते बुधैः। तत्र शकारादीनाम् अग्निसम्बन्धात् आग्नेयत्वात् ऊष्माणत्वात् तत्र अग्निरित्युच्यते बुधैः। अग्निना भेदितो मन्त्रस्त्वग्न्यात्मा व्यवतिष्ठते प्राकारं कल्पयेत्तेन परितः पावकाकृतिम्। ये ज्वालामालिनी या विद्या भवति श्रीक्रमे तद्वत् परितः ज्वालात्मकं प्राकारं कल्पयेत्। अग्निप्राकार मध्यस्थो दुर्निरीक्षो विजायते। परितः अग्निप्राकारे यः स्थितः स दुर्निरीक्षः केनापि द्रष्टुम् अक्षमः तेजस्वी अतीव तेजस्वी भवति। एवं ज्वालामण्डले स्वात्मानं भावयन् ज्वालामालया आत्मानं रक्षितं विभाव्य ततः तेजस्वी जायते। संस्मरश्चक्र गायत्रीं परितश्चक्र मुद्रया ऊर्ध्वाधस्तिर्यगाकार मुद्रयेत् आत्मनो। गायत्री अत्र स्पष्ट न लिखितम्, उद्धारः न कृतम्, अग्रे वक्तव्यम्। सप्तविंशति कीर्तिता, 27 प्रकारा गायत्री कीर्तिता। तत्र चक्र गायत्री भवति चक्राय विद्महे मंत्रनाथाय मंत्रनाथाय धीमहि और प्रचोदयात्। सूक्ष्मोऽथ धीमहि आद्य नवमे ये अग्रे वक्ष्यते। केवलं रक्षार्थम् अग्निप्रकारस्य वर्णनं वर्तते। अग्निप्राकारतः पूर्वं चक्रमुद्रया, चक्रमुद्रा अथवा भवेत्। चक्रमुद्रा प्रदर्श्य अंगुष्ठ कनिष्ठिका संयोजनेन इतरासु उभयोः करयोः मध्यमा अनामा और तर्जन्या सरलीकृते चक्रमुद्रा भवति। एवं भवति चक्रमुद्रा। हृदयं चाथ चक्राय चक्रमुद्रया अग्निप्राकारतः पूर्वं चक्रमुद्रा अथवा भवेत्। अग्निप्राकारं चक्रमुद्रां प्रदर्श्य तदनन्तरम् अग्निप्राकारं भावयेत् इति वा वैकल्पिकम् एतत्। चक्र गायत्री हृदयं चाथ चक्राय विद्महे चक्राय विद्महे हृदय चक्र मंत्रनाथस्य आदि विद्महे आदि चक्राय विद्महे मंत्रनाथस्य धीमहि तन्नः किं तन्नश्चक्रः प्रचोदयात्। तन्नः गायत्र्या आद्य नवमे ततश्चैवानिवारितः प्रचोदयात्। समस्तरूपं तु गायत्र्याः दशमं पदम्। उदिता चक्र गायत्री 27 कीर्तिता अथ सौदर्शनास्त्राणां मंत्रानेता निबोधमे। अस्य हिंदी पठ्यताम्। हृदयं नाथ चक्राय, इसके बाद विद्महे, ये चक्र गायत्री का आदि पद है। इसके बाद मंत्रनाथस्य नेत्रादिपदम सूक्ष्मोत धीमहि, यह पद है। गायत्री के आदि पद के अनंतर नवम अक्षर का आरंभ त से प्रारंभ कर ततश्चैवा निवारितः, यह पद कहे। फिर दशम पद पढ़कर समस्त गायत्री पढ़े। इस प्रकार 27 अक्षरों की गायत्री हमने कहा। मंत्र का स्वरूप इस प्रकार है। तन्नः तन्नः और चक्रः न तन्नश्चक्रः तन्नः मंत्रमपि लिखित। मंत्र का स्वरूप इस प्रकार है। हृदयं नाथ चक्राय विद्महे मंत्रनाथस्य नेत्रादिपदं सूक्ष्मोत धीमहि। अनेन कश्चित् प्रामाणिकी पाण्डुलिपि अनुदिता। अस्मिन् बह्व्यः अष्टयः सन्ति।
हृदयं हृदयनाथाय धीमहि हृदयनाथ नाथाय। चक्राय विद्महे अच्छा, मंत्रनाथस्य धीम नेत्रादिपदं सूक्ष्मोत धीमहि। मंत्रनाथाय धीमहि। मंत्रनाथस्य नेत्रादि नाथाय तत्र धीमहि इत्यादिषु षष्ठी इति स्थाने चतुर्थी स्यात्। तदनुसार गायत्र्या आद्य नवमे ततश्चैवा निवारितः। ततः समस्त रूपम तु गायत्र्याः दशमं पदम उदिता चक्र गायत्री सप्तविंशति कीर्तिता। सप्तविंशति संख्या का ये चक्र गायत्री कीर्तिता। इदानीं सौदर्शनास्त्राणां मंत्रान् एतान् निबोध मे। चक्र गायत्री प्रोक्ता, तदनन्तरं चक्रादि अस्त्र मंत्राः, ये शंख चक्र गदा पद्म इत्यादि गुणान् दधानोष्टगुणोष्टबाहु अष्टबाहुः भगवतः पुरुषोत्तमस्य आयुधानाम् अत्र उद्धारः क्रियते। ओम नमो भगवन् विष्णो सर्वेषामादिमं समं चक्रमूर्तिधरेत्येवं गदामूर्तिधरेति च। शार्ङ्गमूर्तिधरेत्येवं खड्गमूर्तिधरेति च। चक्राद्यस्त्रचतुष्कन्तो ततः सेनापते पदं सर्वत्र समुच्चार्य वदेत् प्रातिस्वितं। ततः मन्त्रनाथो भवेत् चक्रे ये कति सन्ति अत्र? षड्वर्णोऽथ गदादिषु। चक्रः एकः, गदा द्वितीयः, शार्ङ्गः तृतीयः, खड्गः चतुर्थः, चतुर्थः। चतुष्कम चतुष्कम तो अत्र शंख और पद्मयोः अस्त्रेण अस्त्र रूपेण गणना न कृतम्। सर्वत्र समुच्चार्य वदेत् प्रातिस्वितं। मंत्रनाथो भवेत् चक्रे षड्वर्णोऽथ गदादिषु कौमोदकी महाशार्ङ्गं महाखड्गे द्युतीरयेत् वर्मास्त्रे च ततो युञ्ज्यात् एष मौन विधि क्रमः। वज्रास्त्रे वर्मास्त्रे कवच वर्मास् कवचाय कवच कवचे मौन विधि क्रमः तत्र एतेषां मौन विधि क्रमः। ततः सेनापति पदम सर्वत्र सममुच्चार्य वदेत् प्रातिस्विकं। ततः ये येषां चक्र गदा शार्ङ्ग इत्यादीनां खड्ग इत्यादीनां षड्वर्णोऽथ गदादिषु षड्वर्णः मंत्र ये ओम नमो भगवन् ओम नमो भगवान विष्णु ओम नमो भगवन् विष्णोः चक्रमूर्तिधराय नमः। ओम नमो भगवन् विष्णु गदामूर्तिधरः। ओम नमो भगवन् विष्णु शार्ङ्गमूर्तिधरः। ओम नमो भगवन् विष्णु खड्गमूर्तिधरः। ओम नमो भगवन् विष्णु चक्राद्या अस्त्रचतुष्टयं ततः सेनापति पदम्। सेनापति पदम् इति सेनापति संबुद्धम् सर्वत्र सममुच्चार्य चक्राद् अस्त्रचतुष्कं तु ततः सेनापति। ये पञ्चचत्वारिंशत्तमः अस्य उत्तरार्धं पुनः पठ्यते, अनुवादं पठ्यते। गदाधर उच्चारण। चार चक्र अस्त्र के बाद तुल्य रूप से सेनापति पद कहकर प्रतिस्विक कहे। इस प्रकार 6 वर्णों से गदा आदि अस्त्रों में एवं चक्र में रहने वाली मंत्रनाद गायत्री होती है। फिर कौमोदकी महाशार्ंग महाखट का उच्चारण करे, फिर कवच का अस्त्रों में संयोजन करे, जिनका उच्चारण मौन होकर करें। मौन विधि कश्चित् अत्र विमर्श रूपेण मंत्रमपि दत्तं स्वामीजी। चक्रमूर्तिधर गायत्री तत्र ओम नमो भगवन् विष्णु चक्रमूर्तिधर सेनापते पुरातिस्विकं कवचाजुहुम्। ओम नमो भगवान् विष्णु कौमोदकी सेनापते पुरातिस्विकं कवचाजुहुम्।
ओम नमो भगवान विष्णु। प्रातिस्विकं हाँ, न वक्तव्यम्। हाँ, प्रातिस्विकं नाम हाँ, प्रतिवारं प्रति प्रतिवाद प्रति प्रति आयुधम् एवं ब्रूयात्। प्रातिस्विकम् इति मन्त्रस्य भागः नास्ति। नास्ति पर अभी तो अत्र है लिखित मतलब ओम नमो किञ्चित् केषाञ्चित् मते भवेत् भवेदपि भवेद। किञ्चित् ओम युक्ति नमो अत्र सेनापते चाहे हम खड्ग गायत्री ओम नमो भगवते विष्णु महाखड्ग सेनापते प्रातिस्विं कवचाय हम इति कवचाय होम् प्रतिवार प्रातिस्विकम् एकैकं प्रातिस्विं प्रतिवारं कर्तव्यम्। प्रतिवारं तत् अस्य मन्त्रनाथ इति नामः भवति नाम नाम भवति। इमा इमाश्चक्रो गायत्र्याश्चक्रादीनाम् उदीरिता। चक्रादीनां चक्रस्य पुरा प्रोक्तं चक्रगायत्री। तदनन्तरं शंख शार्ंग खड्ग और सर्वेषां कौमोदकी महाशार्ंग महाखड्ग इत्यादीनां वर्म अस्त्र एतेषामपि गायत्र्याः प्रोक्ताः। इदानीं शंखादिमन्त्रः। ओम नमो भगवन् विष्णु सर्वेषां समं शंखमूर्तिधरेत्येवं हलमूर्तिधरेति च मुसलमूर्तिधरेत्येवं शूलमूर्तिधरेति पदं पश्चात् सर्वेषां तुल्यमुच्यते। किन्तु अत्र मन्ये नमः इति मन्त्रात् नमस्य स्वाहा स्वधा लङ् वषट्योगात् च चतुर्थी भवति। ओम नमो भगवते विष्णवे शंखमूर्तिधराय नमः। ओम नमो भगवते विष्णवे हलमूर्तिधराय। ओम नमो भगवते विष्णवे मुसलमूर्तिधराय। ओम नमो भगवते विष्णवे शूलमूर्तिधराय। एवं मे समीश्लिष्टतरं प्रतिभाति। अत्र महापाञ्चजन्याय इति चतुर्थी क्वचित् चतुर्थी सम्बुध्यन्ते अपि चतुर्थी भवति। अतएव ओम नमो भगवन् विष्णु शंखमूर्तिधर सेनापते महापाञ्चजन्याय स्वाहा इति अत्र विमर्शे अच्छा टीकायां वर्तते। अच्छा सेनापते पदं पश्चात् सर्वेषां तुल्यम् उद्धरेत्। महात पाञ्चजन्याय स्वाहेत्यादि एकाधिको मनुः पाञ्चजन्यस्य महापाञ्चजन्याय स्वाहा महापाञ्चजन्याय स्वाहा महाहलाय स्वाहा पाञ्चजन्याय स्वाहा महाहलाय स्वाहा एकाधिकः स्मृतः। अपरः अपि मन्त्रः महाचमुसलाय अथ स्वाहा इति अभ्यधिको मनुः महाशूलाय स्वाहेति चाप्यधिको मनुः। इमाश्चतस्रो गायत्र्यः शंखादीनां प्रदर्शिताः दण्डादीनां मथाष्टानाम् इमान् मन्त्रान् निबोध मे। एतेषां शंख मुसल हल शूल एतेषां मन्त्राः प्रोक्ता। दण्डादि अस्त्रमन्त्राः नमो भगवते विष्णु सर्वेषाम् आदितः समम्। ओम नमो भगवन् विष्णु दण्डमूर्तिधराय। दण्डमूर्तिधरा इति सम्बुध्यन्तं यदि स्यात् शोभनं प्रतीयते। ओम नमो भगवते विष्णवे दण्डमूर्तिधराय। येन नमः इति पदस्य सुष्ठु संगतिर्भवति। ओम नमो भगवते विष्णवे कुन्तमूर्तिधराय। कुन्तः अपि आयुधविशेषः। अत्र मन्त्रमपि दत्तम्। ओम नमो भगवन् विष्णु दण्डमूर्तिधर सेनापते महादण्डाय नमः इति। अच्छा तो सभी एक एव मन्त्रः होता शोभनं। तच्च वैष्णवागमेषु यथा लिखितं तथैव अनुदितं। दण्डमूर्तिधरा ओम नमो भगवन् विष्णु सेनापति महादण्डाय नमः। महादण्डाय नमः। ओम भगवन् विष्णु कुन्तिमूर्धर सेनापति महाकुन्ताय नमः। श्रवणम्। महादण्ड महाकुन्त महाशक्ति महापाश महांकुश। अंकुश कुलिश वज्रः परशुमूर्तिधरायते शतमुखेति शतमुखधरायते अनलाय शतघ्नी शतमुखः भवति। अनलमूर्तिधरेत्येवं प्रातिस्विकपदक्रमः। पुनः एतेषां
सेनापति पदम पश्चात् सर्वे संबुध्यन्ते भी नमः इति लगति। सर्वेषां समुच्चरेत्। अनलमूर्तिधर प्रातिस्विक अनलमूर्तिधर सेनापति महादंडाय अथ नमो मंत्रः एवाधिकस्मृतः। महाकुंताय नमः एकोधिकः स्मृतः। एकोधिकः नाम अपरः मंत्रः। महाशक्ते च नमो मंत्रोप्येकोधिकः स्मृतः। महापाशाय च नमो मंत्रेप्येकोधिकः स्मृतः। एवं शंखः शंखः कुलिशः परशुः शतमुख इत्यादि। अयं मंत्रत्रयं त्रिशतवर्णो वह्न्ययुधप्रभः इति अस्त्राणाम् इमे मंत्राः स्वरूपतस्ते निदर्शिताः। अत्र अनुक्तस्य संहितान्तरात् ग्रहणम्। तो ये एते कति जाता महाशतमुखः महापरशुः द्वितीयः महाकुलिशः तृतीयः अंकुशः चतुर्थः पाशः पंचमः शक्तिः षष्ठः सप्तमः महादंडः अष्टमः महापरशुः ये आहत्य कति मंत्राः सन्ति? अष्टमन्त्राः। तो अष्टसु ये अत्र न उक्ताः येषाम् अत्र उल्लेखः नास्ति ते अन्यत्र संहितान्तरात् तेषां ग्रहणं भवेत्। आधाराद्यासनाकारो द्वारपर्यन्त पूजनं मुद्रा च विविधाकारा यस्य यस्य च यादृशी अभिषेक विधिश्चैव दीक्षा नियमयेव च भूतशुद्धिविधिश्चैव ध्यानानि विविधानि च सर्वं जयाश्रुतं कार्यं तद्वैशेषिकं विना अमुद्राणां इहास्त्राणां दण्डादीनां महामुने कार्या समन्विता दिव्या शक्तिमुद्रास्त्र मुद्रया इति ते लेशतः प्रोक्तः सुदर्शन विधिक्रमः ग्रहणादि प्रकारोऽयं वक्ष्यते शृणुतं मुने। मंत्रादीनां ग्रहणं कथं स्यात् इति श्वः अध्येष्यामः। ओम धवलनलिन राजत चंद्रमध्ये निषण्णं करधतवरपाशं साभयं साङ्कुशं च गलदमृतरसार्द्रं चन्द्रभग्न्यर्गनेत्रं स्वकरकलितमुद्रावेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। द्वारेशानवरन्ध्रगा हृदयवो वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकं त्वाधारशक्त्यात्मकं चिद्देवोऽथ विमर्शशक्त्यसहितः षाड्गुण्यमङ्गावली लोकेशः करणानि यस्य महिमा तं नेत्रनाथं स्तुमः। तं नेत्रनाथं स्तुमः। अद्य किमध्येयम्? दिवाकर जी सन्ति किं? गता वा? अस्मि स्वामीचरण अस्मि। नेत्रतन्त्र ग्रन्थः वर्तते मम पार्श्वे अस्ति। अद्य किं 12मः कः आनिकः कः उल्लासः उद्योतः? अहं न जानामि। अच्छा, ह्यः अस्माभिः उग्रं ध्यानं तदनन्तरं भगवतः परितः कस्मिन् दिशि का देवता वर्तते तस्याः देवतायाः कीदृशं ध्यानम् अस्ति तत् अधीतमस्ति। अधीतम् आसीत् जी। कः अधिकारः? पंचमः। दशमाधिकार 12 कः अधिकारः आसीत्? 12 अधिकारः। न्यासादिविधानम् अपि अनेनैव कार्यम् इति अस्यापि असकृत आवृत्तिः जाता।
तत्र तत्पुरुष ईशान वामदेव अघोर सद्योजातादिभिः यथा साधारणानां मंत्राणां कराङ्गन्यासः षडङ्गन्यासः क्रियन्ते तद्वन्न करणीयम् एवं अनेनैव मृत्युजित मंत्रेणैव न्यासादिकं विधेयम्। जी। द्वादशोऽधिकार द्वादशोऽधिकारः। यत्कामान्त मुझसे पृष्ठ संख्या अच्छा भवतां पार्श्वे काचित् टीका वर्तते। द्वादशः। हाँ, द्वादश। यत्कामान्त चलो पठ्यताम्। यत्कामान्तकमप्यनन्तजनता कामैकसम्पूर्णं तद्विश्वान्तकमन्तकान्तकमलं यच्चाकुलं सत्कुलं सर्वोल्लासि समग्रभेददलनात्राणं त्रिलोक्याः परं शार्वन्तन्नयनं स्वधामनयनं धामत्रयात्मस्तु महा ऊर्ध्वदक्षिणवामस्रोतो रूपताम् उन्मील्य तदविभेदसारकुलाम्नायमयतामपि मृत्युजिन्नाथस्य दर्शयितुं श्रीभगवानुवाच। अत्र ऊर्ध्वाधः इति स्पष्टम्। ऊर्ध्वार्ध पार्श्व इति पंचस्रोतः तत्पुरुषेशेन ईशान वामदेव सद्योजात अघोरादिव्यपेक्षया भवति। तस्मिन् आगमे ऊर्ध्वाधः स्रोत इति यत् प्रोक्तं दक्षवामः तत् तत्पुरुष ईशान वामदेव सद्योजात मुखादिव्यपेक्षया अस्ति। श्री भगवान पठ्यताम्। अथा संप्रवक्ष्यामि कुलाम्नाय निदर्शनं यागं होमं जपं कार्यं येन सर्वमवाप्नुयात्। कुलाम्नाये निदर्शनं प्रकाशो यस्य तादृशं कार्यं कर्तव्यं याग होमादि सम्यक् संप्रवक्ष्यामि येन साधकः सर्वं भोगं मोक्षं प्राप्नोति। तत्रादौ ऐशान्यादिवायव्यदिगन्तं गणेशवट पगुर्वादीन् प्राग्दक्षिणपश्चिमासु श्रीखगेन्द्रकूर्ममेषनाथान् सदूति सन्तानान् उदीच्यां श्रीमच्छन्द कुंकुणाम्बादि सहित साधिकार राजपुत्र षट्कं भवता तंत्रालोकस्य ये स्मर्यते किम्? ओवल्लयः यत् ओवल्ली इत्यादीनां प्रसंगः आसीत् तंत्रालोके न स्मर्यते। भवान् 32तमे यद्वा 29तमे आदिके भवान् आसीत् तत्र अच्छा ये यागहोमः कथं क्रियते तत् कुलाम्नाये यथा निर्दिष्टं तथैव करणीयम्। येन साधकः सर्वं भोगं मोक्षं प्राप्नोति। आदौ ऐशान्यादि वायव्यदिगन्तं दिक्षु ऐशान्यां गणेशः गणेश गुरु प्रागादिक्षु खगेन्द्र कूर्म मेष नाथः
सदूतीन् अत्र खगेन्द्र इति पदेन अस्माकं क्रमे पक्षिराजः शालुवेशः शरभः निर्दिश्यते। येषां मते खगेन्द्रः कश्चित् अपरं भवति। सदूती दूती सन्तानान् उदीच्यां मच्छन्द श्रीमच्छन्द कुङ्कुणाम्बादि सहिता। मच्छन्द इत्यस्य मत अस्य नैऋतिकी व्युत्पत्तिः वर्तते। मति आत्मानम् आच्छादयति मच्छन्दः। कुङ्कुणाम्बादि साधिकार राजपुत्रः। तत्र साधिकार षट् राजपुत्राणां वर्णनम् आसीत्। ओवल्लयः इत्यादि ओवल्लीनां प्रसङ्गे 30तमे आहनिके 29तमे आहनिके तदूतीकम् इति तत्र दूतीयागः अपि वर्णितम् आसीत्। तत् सर्वं मनसि स्थापनीयम्। इहत्य मन्त्रपूर्वं पादान्तम् अर्चयेदिति। इहत्य दूतिकम् इति मन्त्रपूर्वकं पादान्तम् अर्चयेत्। ये पाद्यन्तम् इति मन्ये श्रेष्ठतरः पाठः स्यात्। अथ एतद् योगगुरुपङ्क्तयः गणेश बटुक गुरु इत्यादीनाम् ईशानादि वायव्यादिकं भवति। और ये यदि बहिर्यागः भवति बहिः मण्डपादौ क्रियते तर्हि एवं भवति। यदि अन्तर्यागः गृहे और प्रावृते प्रकोष्ठादौ भवति तत्र कुलयाग प्रसंगे तंत्रसारे अपि अस्माभिः अधीतं। तत्र आग्रहः नास्ति। वेद्याः सन्निकटम् एव एतेषां स्थापना स्यात्। अथ एतद् युगगुरुपङ्क्तयः पदमध्ये तु सम्पूज्यो भैरवः पूर्वजोदितः पूर्वादिदिग्दलावस्था यष्टौ देव्यः स्वभावतः। भैरवः एकवचनम्, अष्टौ देव्यः ब्राह्म्याद्यष्टकं स्वभावतः। ब्राह्मादिदेवतानां च स्वरूपायुधवाहना ब्रह्मादीनां स्वभावत इति तदीयेन सृष्ट्याधिकारिणा स्वरूपेण एतेषाम् अर्चनां कुर्यात्। स्वानि ब्रह्म संबंधीनि स्वरूपा आयुधवाहनानि यासाम्। रूपः ब्रह्मादीनां चतुर्मुखः कमण्डलुधरः इत्यादिवत् नामतो दर्शयति। नामतो नाम ब्रह्मादीनां यथा भवति रूपादिकं तथैव ब्राह्म्यादीनाम् अपि भवति। ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही चैव माहेन्द्री चामुण्डा बहुरूपिणी। अत्र ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री चामुण्डा तदनन्तरं ये कति सन्ति सप्त एव जाता। 1 2 3 4 5 6 7 बहुरूपिणी अर्थात् महालक्ष्मी। यतोहि अष्टानाम् अत्र प्रसङ्गः वर्तते। अष्ट इति प्रोक्तं न वा? आद्याश्चतस्रः पूर्वदक्षिणादिदिक्षु अपरा ईशान वायव्यादिविदिक्षु एवं अनुलोम प्रतिलोमाभ्यां सर्गसंहारक्रमकोडीकारो भवति इति गुरवः। येषां गुरुक्रमेण ये उद्योतकारः कः? क्षेमराजः। क्षेमराजस्य गुरुः माहेश्वराभिनवगुप्तः। माहेश्वराभिनवगुप्तमते ये आद्याः ब्राह्मी कौमारी वाराही चामुंडा दिक्षु माहेश्वरी वैष्णवी ऐन्द्री और महालक्ष्मी विदिक्षु आसाम रूपायुधासन भेदं स्फुटयति। नामादि रूपान्तं स्वरूपम् आसाम स्ववाहनम्। तद्वद्यथा भूषणवाहन ये भवति येषां सप्तशत्याः सप्तमे अध्याये वर्तते दिवाकर महाभाग। युद्ध्यर्थम् आययोः शक्तिः यथा भूषणवाहना इति सप्तमे अध्याये येषाम् आसां शक्तीनां निरूपणम् अस्ति। कवचेपि वर्तते, चण्डी कवचेपि वर्तते। ब्राह्मी हंस समारूढ़ा माहेशी वैष्णवी तथा ब्राह्मी हंस समारूढ़ा कौमारी शिखवाहना ब्राह्मी हंस समारूढ़ा वैष्णवी गरुड़ासना माहेश्वरी गरुड़ासना श्री दुखारूढ़ा कौमारी शिखवाहना
कौमारी लक्ष्मी देवी पदम हस्ता हरिप्रिया श्वेत रूप धरा देवी ईश्वरी विकवाहना ब्राह्मी अंश समारूढ़ा सर्वा वर्ण भूषिता। तो तद्वत् आसां रूप आयुध आसन भेदं स्फुटयति। ब्रह्मादि रूप बहुरूपान्तं रूपम् आसां स्व अत्र बहुरूपा या अस्माभिः महालक्ष्मी इति मन्यते सा अस्मिन् तन्त्रे बहुरूपिणी। अस्याः एव भैरयत्पुरा अस्मिन् रौद्रध्याने रक्तवर्णा भैरवस्य अंकोपवेशिनी या भवति सा बहुरूपिणी। अस्या एव नाम्ना बहुरूपगर्भः इति बहुविधः तंत्रशास्त्रे वर्णनं वर्तते। आद्याश्चतस्रः पूर्वदक्षिणादिदिक्षु अवरा एष वायव्यादिदिक्षुः अनुलोम प्रतिलोमाभ्यां सर्गसंगारक्रम क्रोडीकारो भवति इति गुरवः। आसां रूपायुधासन भेदं स्फुटयति। ब्राह्म्यादि बहुरूपान्तं रूपम् आसां स्ववाहनम् स्वायुधं चैव सर्वासां स्वरूपेण विभूषितं। ब्रह्मादीनां यत् अरुणत्व चतुर्भुजत्वादि रूपं तदैव आसां रूपं तद्वाहनमेवम् एव च वाहनम्। हंस वृष मयूर गरुड़ ऐरावत इति प्रमादः ऐरावत। कुंभीर ये यः कुंभीराः अस्माभिः मीमांसितं कुंभीरः कश्चित् ये किमन्ते उद्यन् समुद्यादुत वा पुरीषा शेनस्य पक्षा हिरणस्य बाहु उपस्तुत्यं महिजातं ते अरवन्। अस्मिन् कुंभीर इत्यस्यैव वर्णनम् अस्ति। कुंभीरः कश्चित् तस्य पुच्छ मत्स्य सदृशं भवति, बाहु हरिण सदृशं भवति, शेन तस्य पक्षाः भवन्ति और कश्चित् घोटक सदृशं मुखं भवति। एवं विधा कश्चित् जीवविशेषः समुद्रे तस्य नाम भवति कुंभीरः। कुंभीरः कुंभीरप्रेतरूपं वाहनं हंसस्य ब्राह्म्या हंसः वैष्णव्याः कौमार्या मयूरः वैष्णव्या माहेश्वर्या वृषः कौमार्या मयूरः वैष्णव्या गरुडः ऐरावण वाराही महिषासना इति किन्तु अस्मिन् ऐरावणम् इति लिखितम्। अत्र वाराहीषु तत्र वाराह्यास्तु यतो हि ये लिखितं पुरा किमति इति गुरवः तत्सर्वं गुरुमुखैः वेद्यम् इति कश्चित् व्युत्क्रमः प्रतीयते। कुंभीर प्रेत रूपम प्रेत संस्था तो चामुंडा लक्ष्मी पद्मासना देवी लक्ष्मी पद्मासना भवति। अत्र लक्ष्मी कुंभीर वाहन कुंभीर ऐरावत कुंभीर प्रेत रूपम तदायुधमेव चायुधम तेषां ब्रह्मादीनां यत् किमपि आयुधं तदैव तानि एव आयुधानि एतासामपि देवीनां दंड त्रिशूल शक्ति चक्र वज्र खड्ग रूपम एतच्च दक्षिणहस्ते एतच्च आसनानि सर्वं स्वेन स्वभावेन भ्राजमानम् अन्यत्र हस्तत्रये साधार विधिमाह कपाल खड़वांगधरा वराभय करोद्यता वामो वरदः। स्पष्टम्? दिक्क्रमेण न्यासमुक्त्वा पंक्तिक्रमेण प्याह। दिक्क्रमेण दिक्षु विदिक्षु इत्यादि ब्राह्म्यादीनां विन्यासः इदानीं पंक्तिक्रमेण पंक्तिष्ठा वा यजेत् देवी। तो यथा कुलयागे अंतःयागे यत् स्वप्रकोष्ठे प्रावृते गृहस्य कक्षादौ यत् क्रियते तत्र वेद्याः पुरतः तत्र प्रागादिदिक्षु न क्रियते किन्तु पंक्त्यामेव क्रियते पंक्तिक्रमेण। तत्तन्त्रसारे अस्माभिः अधीतं पंक्तिष्ठा वा ये देवी सर्वाभीष्टफलप्रदा देवस्य सव्यापसव्ययोश्चतुष्कं चतुष्कम् इत्यर्थः। सर्वेषामेव शान्त्यर्थं प्राणिनां भूतिमिच्छता
भूरि यागेन यष्टव्या यथा कामानुरूपतः शान्तिकादौ सितादि रूपेण यथा कामानुरूपतः तत्र श्वेत तत्र सर्वश्वेतोपचारैः रक्ते रक्तोपचारैः कृष्ण आसवादिभिः यथा कामनाभेदेन तत्तत् द्रव्यैः यष्टव्या इति अस्य तात्पर्यम्। महासंभारेण यतस्ते आसामेव प्रसादेन राज्यं ये एतावता राजरक्षा इत्यस्य वर्णनं भवति। राजसु स्वस्थेषु शतसु अपि देशे सौमनस् देशे शान्तिर्भविष्यति। यदि राजानः रुग्णाः तर्हि तस्य प्रजापि उद्विग्ना स्यात्। आसामेव प्रसादेन राज्यं निहतकण्टकं भुञ्जते सर्वराजानः सुभगा यवनीतले। ये महासंभारेण महता संभारेण यत् प्रोक्तं भूरि योगेन यष्टव्या यत् प्रोक्तं तत्तु यस्य कस्यापि ये हालिक जांगलिकानां वशे नास्ति बहु धनं क्षपयितुं। तो अर्थात राजप्रसादेन आसामेव प्रसादेन यतो राज्ञां निहतकण्टकं राज्यं भवति अतएव भुञ्जा एवं सूच्यते यत् राजभिः एव एवं करणीयं। राजरक्षा एव अत्र प्रधानम्। तस्माद् यस्मादेतद् जगत् सर्वं देवीनां तु स्वभावजम् एता योनिस्वरूपास्तु देवादिः जगतः प्रिये सर्वास्तास् दुःख सर्वदुःखौघहारिण्या प्राणिनां प्रिये रक्षन्ति मातृवच्चैताः पालयन्ति जगत् सदा विश्वकारणत्वात् विश्ववद्भूतसर्गं स्वतः एव रक्षन्ति किं पुनरचिता इत्यर्थः। विश्वम् एतस्मात् जायते विश्वं च येभ्यः स्वतः एव विश्वस्य रक्षणादौ नियोजिताः मातरः ब्राह्म्यादिमातरः। तो यदि पुनरर्चिताः यदि स्वतः एव विश्वस्य रक्षणे नियुताः सन्ति यदि अर्चिताः प्रसादिताः रक्षां कुर्वन्ति इत्यत्र किम् आश्चर्यम्। किं च कोष्ठे वा कार्षिका यद्वत् शक्तिरूपं जगत्प्रिये प्रलये धारयन्ति स्म सृजन्ति पुनश्चता। कोष्ठे वा तत्र कोष्ठे कुसूले यत्र अन्नादीनां भाण्डारः भवति। कुसूलः नाम यत्र अन्नादीनां धान्यं यत्र संगृह्यते तस्य नाम कोष्ठे। कार्षिका कोष्ठे वै कार्षिका यद्वत् शक्तिरूपं जगत्प्रिये प्रलये धारयन्ति। यथा कोष्ठे कुसूलादौ जनाः कार्षिका कृषिवलाः धान्यं तत्र धारयन्ति संगृह्णन्ति धान्यं तद्वत् शक्तिरूपं जगत् इमा देव्यः ब्राह्म्यादि देव्यः जगतीं धारयन्ति प्रलये धारयन्ति स्म सृजन्ति पुनश्चता। प्रलये गतप्रलये इति व्यपेक्षया स्म अनद्यतने प्रलये धारयन्ति स्म सृजन्ति पुनश्चता। भूयः स्यात् प्रतिमीलनम् इति तर्कशास्त्रे प्रसिद्धम्। यहाँ पे वर्तते वैदिके पे वर्तते यथा पूर्वम् अकल्पयत् सृजन्ति पुनश्चता। यथा कृषिवलाः प्रलये पौषमासात्मनि संहारकाले शक्तिरूपं बीजावस्थावशेषं स्थावररूपं जगत्कोष्ठे कुशीले धारयन्ति। यथा कृषिवलाः कर्षकाः पौषमासे संहारः भवति तदनन्तरं हैत्यं हेमन्त शैशिरं न जाने किं किं भवति। ग्रीष्मर्तौ प्रावृषि यत् धान्यम् उत्पद्यते तं इमे तत्र संगृह्णन्ति कुसूले कोष्ठे कुसूले नाम यत्र भाण्डारगृहे यत्र धान्यं संगृह्यते ग्रामादिषु तस्य नाम किं भवति बहुत भाषायां இதுக்கு என்ன சொல்லுவோம்? कुसूलः कोष्ठे कुसूल कुष्ठागारः
पुनःसृजन्ति वा अपोन्मुखं कुर्वन्ति वापोन्मुखं वपनादिकं कृत्वा पुनः तस्य सृजनं भवति। देव्यो एवमेव संस्कारशेषं विश्वं जगत्संहारकालेषु देव्यः पुनः सृष्टिन्मुखं सम्पादयन्ति। देव्यः नाम ब्राह्म्यादीनि यदवच्च कार्षकाः काले फलाय तद्वत् फलदा ब्रह्मकर्षया। दृष्टान्ते कर्षकाः कुसूलादौ यथा धान्यं संगृह्णन्ति बीजं संगृह्णन्ति काले संप्राप्ते तस्य वपनं कुर्वन्ति, एवमेव भगवती ब्राह्म्यादि भगवती या अष्टविधा परिणता या भगवती चित्शक्त्यात्मिका भगवती वर्तते परादेवी। सा सृष्टिबीजं स्थापयति। बीजावस्थापन प्रविलापनतस्तानि अवस्थापनम् अवस्थितं बीजं पुनः प्ररोहाय जगत्याः ब्रह्म सिसृक्षया ब्राह्म्यादि देव्याः यद्वा देवी एव सामान्या सा तद्वत् सृष्टिं करोति। काल इति वसन्ते फलदा इति देव्या ब्रह्मणो यः कल्पः स्वदिनात्मा तत्र या सशिक्षा तया हेतुभूतया ब्रह्मकल्पशब्दः सदाशिवान्त दिनोपलक्षणपरः। देव्य एव हि तत्तत् सदाशिवादि ब्रह्मान्तकारणाधिष्ठानेन सृष्ट्यादि कुर्वते। यदुक्तं श्री स्वच्छन्दे ब्राह्मी नाम विभो शक्तिर्यत्रेच्छा तत्र पातयेत्। तथा वैष्णव्यास्तु स्मृतो विष्णु। अग्रे पठ्यताम्। कल्पादोकल्पमध्यान्ते व्याप्नुवन्ति जगच्चताः तस्मात् सर्वप्रकारेण शान्त्यर्थं हितकारिकाः यष्टव्या देवी होतव्या ध्यातव्याः सिद्धिकामदः होतव्या इति होमेन तर्पणीयः सिद्धिकामद इति सिद्धि। यथा कल्पादौ सृष्टेः पूर्वं कल्पमध्यान्ते यदानीं स्थितिकृत्यं भवति व्याप्नुवन्ति जगच्चताः ता देव्याः जगतीं व्याप्नुवन्ति। तस्मात् सर्वप्रकारेण शान्त्यर्थं हितकारिकाः अतएव सा एव या सृष्टेः पूर्वम् आसीत् इदानीमपि या जगतः स्थितिं करोति यस्मिंश्च जगत् प्रलयं प्रविलीयते ता सर्वशक्तयः साक्षात् शक्तयः एव सा हितकारिकाः भवन्ति। सा यतो हि हितकारिका अतएव यष्टव्या होतव्या धातव्या कैः सिद्धिकामनया। होतव्या इति होमेन तर्पणीया सिद्धिकामति सिद्धिकामेन। यो न पूजयते किं वर्तते यो न पूजयते नित्यं भक्त्या चण्डिकां भक्तवत्सां स्मीकृत्य पुण्यानि निर्दहेत् परमेश्वरी वर्तते दिवाकर महाभाग। यः न पूजयेत अग्रे न स्फुरति। यो न पूजयेत् नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी। कुञ्जिका स्तोत्रान्ते वर्तते चण्डीचरित्रे वर्तते। अतएव सिद्धिकामनया यष्टव्या होतव्या। सर्वबीजैः श्रीमद्भक्तैः तिलैवा कथं होतव्या सर्व एतावता इदानीं ब्राह्म्यादि देवतानां होमादिकं कथं करणीयम् इत्यस्य निरूपणं भवति। सर्वबीजैः श्रीमद्भक्तैः तिलैर्वा श्रीफलैः शुभैः सर्वबीजैः सप्तधान्यैः पुष्पैर्वा सुप्रशस्तैः फलैर्वाण्यैः सुहोमितैः अनुकूलैः फलैः पुष्पैः सर्वबीजैः त्रिमधुना त्रिमद्भक्तैः त्रिमधुना अभ्यक्तैः तिलैः श्रीफलैः वा देवीं हुनेत तर्पयेत् इति भावः। सर्वसिद्धिप्रदा दिव्यः सर्वकामफलदा फलप्रदा सर्वसिद्धिप्रद स्वभावत्वात् सर्वाणि कामफलानि प्रदत्ति इत्यर्थः।
अत्र च सर्वकामप्रदो होमस्तिलैशस्तो घृतान्विते। अत्र सर्वः इति अत्र प्रमादः कश्चित् मुद्रणे प्रमादः वर्तते। सर्वकामप्रदः वर्तते। तिलैः घृतान्वितैः सर्वकामप्रदः होमः भवति। गुग्गुलाभ्यां भवति धनधान्यार्थम्। अधमा विपुला सिद्धिर्भवति श्वेतारविन्दैः श्वेतकमलपुष्पैः आज्यायैः। तत्र शुष्कैः इति भङ्ग्या प्राप्यते, यतोहि नूतनं यत् सद्यः उत्फुल्लं कमलं तस्य होमः न शक्यते। अतएव पूर्वमेव शुष्केन अरविन्दैः कमलपुष्पैः आज्येन घृतेन अभ्यक्तैः बिल्वैः श्रियः राज्यश्रियम् आप्नुयात् इति अन्यत्र ऋग्विधाने यजुर्विधाने इत्यादि स्वच्छन्दोक्तम् अनुसर्तव्यम् इति शिवम्। विश्वसर्गादिकृत विश्वसर्गादिकृत स्वाभावैरिञ्चादिकुलक्रमात् अकुलो जयति श्रीवान् एकश्चिन्नेत्र भैरवः। विश्वसर्गादियः एतासां ब्राह्म्यादिद्वारेण यः विश्वस्य सृष्टिस्थिति इत्यादि नित्यं करोति वैरञ्चादिकुलक्रमात्, वैरञ्चा ब्राह्मी, तस्य कुलक्रमेण विश्वसृष्टिः अर्थात ब्राह्मी सृजति, माहेश्वरी तस्य पालनं करोति, कौमारी अपि तस्य स्थितिकृत्ये, और वैष्णवी अपि स्थितिं करोति, वाराही निगृह्णाति। एवं कृत्वा चामुण्डा चण्डिका पर्यन्तं संहारः भवति। माहेश्वरी यद्वा बहुरूपा तस्य भवति। बहुरूपा एक एव वर्तते, एका बहुरूपा नाम एका एव ब्राह्म्यादिरूपेण या स्फुरति सा बहुरूपा। बहुरूपा तुरीयरूपिणी बहुरूपा भवति। अकुलो जयति श्रीमान् कश्चित् नेत्र भैरवः। कुलं शक्तिरित्याहो, अकुलः शिव उच्यते। तो शिव ब्राह्म्यादीनां कुलं भवति, तेषां मातृकाक्षराणि भवन्ति। अवर्गः ब्राह्मी, कवर्गः माहेश्वरी, चवर्गः कौमारी, टवर्गः वैष्णवी, सवर्गः भवति वाराही, पवर्गः भवति ऐन्द्री माहेन्द्री, यवर्गः भवति चामुण्डा, शवर्गः भवति महालक्ष्मी यद्वा बहुरूपा। अकुलो जयति श्रीमान्, चिन्नाद भैरवः अकुलः कुलोत्तीर्णः इति श्रीनेत्रतन्त्रे माहेश्वराचार्यवर्य क्षेमराज विरचित नेत्रोद्यूते द्वादशोद्गारः। ओम धवलनलिनराजत चन्द्रमध्ये निषण्णं करधतवरपाशं साभयं साङ्कुशं च वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। गलदं सार्द्रं चन्द्रभग्न्यर्गनेत्रं स्वकरकलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। प्रणमामि नारायण।